नमो आंजनेयम् नमो दिव्यकायम् नमो वायुपुत्रम् नमो सूर्यमित्रम् नमो निखिल रक्षाकरम् रुद्र रूपम् नमो मारुतिम् कामदूतम् नमामि नमो वानरेशम् नमो दिव्यभासम् नमो वज्रदेहम् नमो ब्रह्मतेजम् गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परम्ब्रह्मा तस्मै श्रीगुरवे नमः श्रीवेङ्कटाचलाधीशम् श्रियाध्यासितवक्षसम् श्रितचेतनमन्दारम् श्रीनिवासमहम्भजे अथ सङ्कल्पः श्रीमतो आदिवराहक्षेत्रे विराजमानस्य अखिलाण्डकोटि ब्रह्माण्डनायकस्य पद्मावती जाने भगवतः श्रीवेङ्कटेश्वर स्वामिनः सन्निधौ धर्मविग्रहस्य श्रीरामचन्द्रप्रभो पादसेवकस्य हनुमतः प्रसादेन अस्मिन् भुवने शूचिका क्रिमिजनिता समस्त दुष्प्रभाव निर्मूलनद्वारा सर्वेषां आस्तिकमहाजनानां सर्वविधा सुस्थिरता सिद्ध्यर्थम् विद्या वित्त व्यापार देश रक्षणादि रङ्गेषु सर्वतोमुख अभिवृद्धि द्वारा श्रीरामराज्यस्य पुनः व्यवस्थापनार्थं सद्भावानां सत्संकल्पानां सत्कार्याणाञ्च सर्वतोमुख विजया सिद्ध्यर्थं भारतवर्षस्य अभिवृद्धौ निमग्नानां कर्षकवणिगादीनां उपाध्याय वैज्ञानिक वैद्यादीनां च सर्वेषां कुटुम्बानां आयुरारोग्य ऐश्वर्य सद्बुद्धि इत्यादि सर्वशुभफल प्राप्त्यर्थं श्रीरामचन्द्र रूपान्तरस्य श्रीमतो वेङ्कटेश्वर परब्रह्मणः श्रीमतो आञ्जनेयस्य च परिपूर्ण अनुग्रह सिद्ध्यर्थं श्रीमतो वाल्मीकि रामायण अन्तर्गते सुन्दरकाण्डे यथाशक्ति षष्ठ सर्ग श्लोकपारायणं श्री धन्वन्तरि मन्त्रपारायणं तथा
तथा तथा श्री रामकृष्ण अष्टोत्तर स्तोत्रपारायणंच अन्योन्य साहाय्येन आचार्य मुखेन करिष्यामहे श्रीराम प्रार्थना रामाय रामभद्राय रामचंद्राय वेधसे रघुनाथाय नाथाय सीताय पतये नमः श्री आंजनेय प्रार्थना गोष्पदीकृत वाराशिम मशकीकृत राक्षसम् रामायण महामाला रत्नं वंदे अनिलात्मजम् श्री वाल्मीकि प्रार्थना पूजन्तम् राम रामेति मधुरम् मधुराक्षरम् आरुह्य कविताशाखा वंदे वाल्मीकि कोकिलम् श्री हनुमते नमः अथ सुंदरकांडे षष्ठः सर्गः गृहाद् गृहम् राक्षसानां उद्यानानि च वानरः वीक्षमाणो हि असंत्रस्तः प्रासादांश्च चचारसः गृहाद् गृहम् राक्षसानां उद्यानानि च वानरः वीक्षमाणो हि असंत्रस्तः प्रासादांश्च चचारसः अवप्लुत्य महावेगः रहस्तस्य निवेशनम् ततो नियतु पुप्लुवे वेश्म महापार्श्वस्य वीर्यवान् अवप्लुत्य महावेगः रहस्तस्य निवेशनम् ततो नियतु पुप्लुवे वेश्म महापार्श्वस्य वीर्यवान् अथ मेघप्रतीकाशम् कुंभकर्ण निवेशनम् विभीषणस्य च तदा पुप्लुवे समहाकपिः अथ मेघप्रतीकाशम् कुंभकर्ण निवेशनम् विभीषणस्य च तदा पुप्लुवे समहाकपिः महोदरस्य च गृहम् विरूपाक्षस्य चैव हि विद्युज्जिह्वस्य भवनम् विद्युन्मालेः तथैव च वज्रदंष्ट्रस्य च तथा पुप्लुवे
उप्लुवे समहाकपिः समहाकपिः महोदरस्य च महोदरस्य च गृहं गृहं विरूपाक्षस्य विरूपाक्षस्य चैवहि चैवहि विद्युज्जिह्वस्य विद्युज्जिह्वस्य भवनं भवनं विद्युन्मालेः विद्युन्मालेः तथैव च तथैव च वज्रदंष्ट्रस्य च वज्रदंष्ट्रस्य च तथा तथा उप्लुवे उप्लुवे समहाकपिः समहाकपिः सुकस्य च सुकस्य च महातेजाः महातेजाः सारणस्य च सारणस्य च धीमतः धीमतः तथा च तथा च इन्द्रजितः इन्द्रजितः वेश्मा वेश्मा जगाम जगाम हरियूथपः हरियूथपः सुकस्य च सुकस्य च महातेजाः महातेजाः सारणस्य च सारणस्य च धीमतः धीमतः तथा च तथा च इन्द्रजितः इन्द्रजितः वेश्मा वेश्मा जगाम जगाम हरियूथपः हरियूथपः जम्बुमालेः जम्बुमालेः सुमालेश्च सुमालेश्च जगाम जगाम हरिसत्तमः हरिसत्तमः रश्मिकेतोश्च रश्मिकेतोश्च भवनं भवनं सूर्यशत्रोः सूर्यशत्रोः तथैव च तथैव च जम्बुमालेः जम्बुमालेः सुमालेश्च सुमालेश्च जगाम जगाम हरिसत्तमः हरिसत्तमः रश्मिकेतोश्च रश्मिकेतोश्च भवनं भवनं सूर्यशत्रोः सूर्यशत्रोः तथैव च तथैव च गृहात् गृहं गृहात् गृहं राक्षसानां राक्षसानां उद्यानानि च उद्यानानि च वानरः वानरः वीक्षमाणो हि वीक्षमाणो हि असन्त्रस्तः असन्त्रस्तः प्रासादांश्च प्रासादांश्च चचारसः चचारसः अवप्लुत्य अवप्लुत्य महावेगः महावेगः प्रहस्तस्य प्रहस्तस्य निवेशनम् निवेशनम् ततो नियतु ततो नियतु उप्लुवे उप्लुवे वेश्म वेश्म महापार्श्वस्य महापार्श्वस्य वीर्यवान् वीर्यवान् अथ अथ मेघप्रतीकाशम् मेघप्रतीकाशम् कुम्भकर्ण कुम्भकर्ण निवेशनम् निवेशनम् विभीषणस्य च विभीषणस्य च तदा तदा उप्लुवे उप्लुवे समहाकपिः समहाकपिः महोदरस्य च महोदरस्य च गृहं गृहं विरूपाक्षस्य चैवहि विरूपाक्षस्य चैवहि विद्युज्जिह्वस्य विद्युज्जिह्वस्य भवनं भवनं विद्युन्मालेः विद्युन्मालेः तथैव च तथैव च वज्रदंष्ट्रस्य च वज्रदंष्ट्रस्य च तथा तथा उप्लुवे उप्लुवे समहाकपिः समहाकपिः सुकस्य च सुकस्य च महातेजाः महातेजाः सारणस्य च सारणस्य च धीमतः धीमतः तथा च तथा च इन्द्रजितः इन्द्रजितः वेश्मा वेश्मा जगाम जगाम हरियूथपः हरियूथपः जम्बुमालेः जम्बुमालेः सुमालेश्च सुमालेश्च जगाम जगाम हरिसत्तमः हरिसत्तमः रश्मिके
रश्मिकेतोश्च भवनम् भवनम् सूर्यशत्रोः सूर्यशत्रोः तथैव च तथैव च इति इति सुंदरकांडे सुंदरकांडे षष्ठ सर्गे षष्ठ सर्गे षट् श्लोकाः षट् श्लोकाः श्रीरामस्तुतिः श्रीरामस्तुतिः आपदामपहर्तारम् आपदामपहर्तारम् दातारम् सर्वसंपदाम् दातारम् सर्वसंपदा लोकाभिरामम् श्रीरामम् लोकाभिरामम् श्रीरामम् भूयो भूयो नमाम्यहम् भूयो भूयो नमाम्यहम् फलश्रुतिः फलश्रुतिः बुद्धिर्बलं यशोधैर्यम् बुद्धिर्बलं यशोधैर्यम् निर्भयत्वमरोगिता निर्भयत्वमरोगिता अजाड्यं वाक्पटुत्वं च अजाड्यं वाक्पटुत्वं च हनुमत् स्मरणात् भवेत् हनुमत् स्मरणात् भवेत् श्री हनुमते नमः श्री हनुमते नमः अथ धन्वन्तरि ध्यानम् अथ धन्वन्तरि ध्यानम् अच्युतानन्त गोविन्द अच्युतानन्त गोविन्द विष्णो नारायणामृता विष्णो नारायणामृता रोगान् मे नाशयाशेषान् रोगान् मे नाशयाशेषान् आशु धन्वन्तरे हरे आशु धन्वन्तरे हरे आरोग्यं दीर्घमायुष्यम् आरोग्यं दीर्घमायुष्यम् बलं तेजोधियं श्रियं बलं तेजोधियं श्रियं स्वभक्तेभ्यः अनुगृह्णन्तम् स्वभक्तेभ्यः अनुगृह्णन्तम् वन्दे धन्वन्तरिं हरिं वन्दे धन्वन्तरिं हरिं धन्वन्तरेरिमं श्लोकम् धन्वन्तरेरिमं श्लोकम् भक्त्या नित्यं पठन्ति ये भक्त्या नित्यं पठन्ति ये अनारोग्यं न तेषां स्यात् अनारोग्यं न तेषां स्यात् सुखं जीवन्ति ते चिरम् सुखं जीवन्ति ते चिरम् नमो भगवते वासुदेवाय नमो भगवते वासुदेवाय धन्वन्तरये धन्वन्तरये अमृतकलशहस्ताय अमृतकलशहस्ताय वज्रजलौकहस्ताय वज्रजलौकहस्ताय सर्वामय विनाशनाय सर्वामय विनाशनाय त्रैलोक्यनाथाय त्रैलोक्यनाथाय महाविष्णवे स्वाहा महाविष्णवे स्वाहा वासुदेवाय विद्महे वासुदेवाय विद्महे सुधाहस्ताय धीमहि सुधाहस्ताय धीमहि तन्नो धन्वन्तरिः तन्नो धन्वन्तरिः प्रचोदयातु प्रचोदयातु अथा अथा श्रीरामकृष्ण श्रीरामकृष्ण अष्टोत्तरस्तोत्रम् अष्टोत्तरस्तोत्रम् शरभङ्गोत्तमपद शरभङ्गोत्तमपद मुचुकुन्द मुचुकुन्द वरप्रदौ वरप्रदौ सच्चिदानन्द सच्चिदानन्द रूपाढ्यौ रूपाढ्यौ रामकृष्णौ रामकृष्णौ गतिर्मम गतिर्मम वृक्षवानर वृक्षवानर सेनाढ्य सेनाढ्य वृष्णियादव वृष्णियादव सैनिकौ सैनिकौ परौ परात्परौ पितामित्रौ पितामित्रौ रामकृष्णौ रामकृष्णौ गतिर्मम गतिर्मम ऋषिसङ्घ ऋषिसङ्घ कृतातिथ्य कृतातिथ्य मुनिपत्न्यर्पितोदनौ मुनिपत्न्यर्पितोदनौ निरामयौ निरामयौ निरातङ्कौ निरातङ्कौ रामकृष्णौ रामकृष्णौ गतिर्मम गतिर्मम धराधर धराधर विनिर्भेतृ विनिर्भेतृ गोवर्धन गोवर्धन धरोद्धरौ धरोद्धरौ सुबाहु सुबाहु शतधन्वघ्नौ शतधन्वघ्नौ रामकृष्णौ रामकृष्णौ गतिर्मम गतिर्मम दशास्यान्वय दशास्यान्वय संहर्तृ संहर्तृ दुर्योधन
दुर्योधन कुलांतकौ सर्वभूत हितोद्युक्तौ रामकृष्णौ गतिर्मम मृतशाखा मृगोज्जीवी मृता गोगोप जीविकौ ब्रह्मेन्द्रादि स्तुतिप्रीतौ रामकृष्णौ गतिर्मम शिवलिंग प्रतिष्ठातृ कृतकैलास यात्रकौ निरंजनौ निष्कलंकौ रामकृष्णौ गतिर्मम मृतद्विज सुतोज्जीवी विनष्ट गुरुपुत्रदौ निर्ममौ निरहंकारौ रामकृष्णौ गतिर्मम सरयू यमुनातीरा विहारासक्त मानसौ वाल्मीकी व्यास संस्तुत्यौ रामकृष्णौ गतिर्मम भूमिशार्चित पादाब्ज भूभार परिहारकौ धर्म संस्थापनोद्युक्तौ रामकृष्णौ गतिर्मम राजराज प्रीतिकर राजेन्द्रान्वय पालकौ सर्वाभीष्ट प्रदातारौ रामकृष्णौ गतिर्मम श्रीरामकृष्ण अष्टोत्तर स्तोत्रम् अथ नवग्रह प्रार्थना आरोग्यं पद्मबन्धुः वितरतु नितराम् संपदं सीतरश्मिः भूलाभं भूमिपुत्रः सकलगुणयुताग्विभूतिं च सौम्यः सौभाग्यं देवमंत्री विपुभयशमनम् भार्गवशौर्यमार्किः दीर्घायुस्सैंहिकेयः विपुलतरयशः केतुराचन्द्रतारम् अरिष्टानि प्रणश्यन्तु दुरितानि भयानि च शान्तिरस्तु शुभमेस्तु ग्रहाः कुर्वन्तु मङ्गलम् अधक्षमा प्रार्थना यदक्षरपदभ्रष्टम् मात्राहीनं च यद्भवेत् तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तु ते अथ भगवत्समर्पणम् कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि अथ मङ्गलम् श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनां श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् श्रीनिवासाय मङ्गलम्।
नमो आंजनेयम् नमो दिव्यकायम् नमो वायुपुत्रम् नमो सूर्यमित्रम् नमो निखिलरक्षाकरम् रुद्ररूपम् नमो मारुतिम् रामदूतम् नमामि नमो वानरेशम् नमो दिव्यभासम् नमो वज्रदेहम् नमो ब्रह्मतेजम्